शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य दुरितवक्त्राद्या पारिषद्या परषदं विघ्नं निघ्नं सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमगल्मषं पराशरात्मजं वन्दे शुकतादं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ओम नमो विष्णवे प्रभ विष्णवे श्री वैशंपायनुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्दनवं पुनरेवाभ्यभाषद श्रीयुधिष्ठिरोवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुबन्धकं कमर्चन्दः प्राप्नुयुर्मानवा शुभं को धर्म सर्वधर्माणां भवतः परमो मदः किं जवन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चर्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मदः यद्भक्त्या पुण्डरीकाक्षं सवै रचेनरः सदा परमं यो महत्तेज परमं यो महतभः परमं यो महद्ब्रह्म परमं यो परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वेर्पिदा यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुनाम सहस्रं मे शृणु पापभयापकं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दो निष्ठुप् तदा देवो भगवान् देवकीसुतः अमृतां शुद्बभू बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्तिर्ते विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्री विष्णु दिव्य सहस्रनामस्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनिष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृताक्षुद्भवो वाणिरिति बीजं देवकीनन्दन षष्ठेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खपुरनन्दकी चक्रीति कीलकं शाङ्गधन्वा गदाधरिद्यस्त्रं रडाङ्गमणिरक्षोभेति नेत्रं त्रिसमसमगसामिति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानं श्री महाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः ध्यानं सिन्दूरार्ण विग्रहं शिरोधन प्रदेशे शुचिमणिबलसत्सैकते मौक्तिकानं माला क्लुप्तास्तांसस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिनगदाशङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वेदसलुनिलचन्द्रसूर्यो च नेत्रे कर्णावाशाशिरौ दौर्मुखमभिदगनो यस्य वास्तेयमब्धिः अन्धस्तं यस्य विश्वं सुरनरगरगोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवभूषं विष्णुमीशं नमामि ओम नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भावभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकाय दक्षं विष्णुं वन्दे सर्वलोकैकनाथं सचङ्गचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सकारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ विश्वस्मै नमः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभव प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषः साक्षी क्षेत्रक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानोर्भूतानि निधरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दादा विदादा दुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुष्टस्थविष्टस्थविरो ध्रुवः अग्रह शाश्वत कृष्णो लोकिताक्षप्रदर्दनः प्रभुदस्तिकगुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजाभवः
अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वाधिरच्युतः वृषाकपिरमेयात्मा सर्वयोग विनिसृतः वसुर्वसुवना सत्य समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रभौ श्रवभृर्विषयो निशुश्रवाः अमृतशाश्वतस्ताणुर्वरारोपो महातपाः सर्वगः सर्वविद्वानो विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदाधिजः अनको विजयो जयदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अधीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रयो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश वपु श्रीमान् अमे आत्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्बतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभसुतभा पद्मनाभ प्रजापतिः अमृत्यो सर्वदृसिंह सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शन शास्त्र विश्रुतात्मा सुरारिः गुरुर्गुरु तमोदाम सत्य सत्य पराक्रमः निमिष निमिष स्रग्वी वाजस्परिदुदारदीः अग्रणी ग्रामिणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृतात्मा संवृत संप्रमर्दनः अह संवर्तको वग्निरनिरो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधु जघ्नो नारायणो नरः असंख्ययो प्रमेयात्मा विशिष्ट शिष्टकृत्युजिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाकी वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्त सुतिसागरः सुभुजो दुर्धरो वग्नि महीन्द्रो वसुदो वसुगो नैकरूपो बृहद्रूप शिपिष्ट प्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्र चन्द्रं शुर्भास्कर द्विदिः अमृतं शुद्भवो भानुं शशबिन्दु सुरेश्वरः औषधं जगदस्सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाद पावन पावनोदरः कामः कामकृत्कान्त काम कामप्रद प्रभुः युगाधिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्ट शिष्ट शाशगण्डे दंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदित प्राण प्राणदो वासवानुजः अभानिन्द्रदिष्टान प्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारनुस्तार शूरशौर्यजनेश्वरः अनुकूल शदावर्त पत्नी पद्मनिपेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्दरुद्धो वृद्धात्मा महाक्षोगरुडतुचर अधुलशरभो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् संदिञ्जयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरसः महीधरो महाभागो वेगवानमदाशनः उद्भवक्षोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः त्वरति परमस्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नेयो नेयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव प्रदुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोक्षजः मृदु सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामौषदक्षणः विस्तारस्तावनस्तानु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टोभुर्धर्म युभो महामगः नक्षत्रनेमि नक्षत्र क्षम क्षम समीहनः यज्ञ इज्यो महेजज क्रतुः सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृद सुमुख सूक्ष्म सुगोग सुगत सुकृत मनोहरो जिदक्रोधो वीरबाहुर्विदार्णः स्वावन स्वाविशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सीरत्नगर्भोदनीश्वरः धर्मकृद्धर्मे सहस्रक्षरमक्षरम् अविज्ञादा सहस्रांशुर्विदादा कृतलक्षणः गभस्तिनेमि सत्त्वस्था सिंहो बुधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूत बुद्भोक्ता कबीन्द्रो भूरिदक्षिणः सोमपोमृतवः सोम पुरिजित्पुरुषोत्तमः विनयोजय सत्यसद्धो दार्शाख सत्वदाम्पतिः जीववनेद साक्षी मुकुन्दो मिद विक्रमः अम्बोनेन्द्र नन्दात्मा महोन्दिशयोदकः अजो महार्क स्वभावयोजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवृत शान्त्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुशेन कनकाङ्गदी गुह्यो कबीरो गगनो गुप्त चक्रगदाधरः वेदास्वङ्कोजित कृष्णोदर सङ्घर्षणच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुगति सप्तमः सुधन्वाकण्ड परशो दारुणो द्रविणपदः ध्रुवस्पृशर्वदृग्व्यासो वाजस्पर्धयो निजः त्रिसामसामगस्साम निर्वाणं पेशकं पिशक सन्न्यासकृच्छम शान्तो निष्ठा शान्तिपरायणं शुभांग शान्ति दशष्टा कुमुद कुबलेशयः गोहितो गोपदृग्गुप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृतात्मा साक्षे तक्षम कृच्छिवः श्रीवत्सवक्षा श्रीपास
శ్రీపతి శ్రీమదావరగ శ్రీధ శ్రీశ శ్రీనివాస శ్రీనిధి శ్రీ విభావనగ శ్రీధర శ్రీకర శ్రేయ శ్రీమాన్ లోకత్రయ శ్రేయగ స్వక్ష స్వంగ సదానందో నందిర్ జ్యోతిర్గణేశ్వరగ విజితాత్మ విధేయాత్మ సత్కృతి చిన్న సంశయగ ఉదీర్ణ సర్వదక్ష క్షూర నీశ శాశ్వత స్థిరగ భూషయో భూషణో బుద్ధిర్ విశోగ శోగనాశనగ అర్చిష్మానర్చిత కుంభో విశుద్ధాత్మ విశోధనగ అనిరుద్ధో ప్రతిరథ ప్రత్యక్యోముద విక్రమగ కాలనేమినిగ వీర శౌరి శూరజనేశ్వరగ త్రిలోకాత్మ త్రిలోకేశ కేశవ కేశిక హరికి కామదేవ కామబాల కామి కందకృతాగమగ అనిర్దేశ వపు విష్ణు వీరోనతో ధనంజయగా బ్రహ్మణ్యో బ్రహ్మకృత్ బ్రహ్మ బ్రహ్మవర్ధనగా బ్రహ్మ విద్బ్రాహ్మణో బ్రహ్మి బ్రహ్మజ్ఞో బ్రాహ్మణ ప్రియగా మహాక్రమో మహాకర్మ మహాతేజో మహోరగ మహాక్రదుర్ మహాయజ్వ మహాయజ్ఞో మహాకవి స్తవ్య సభ ప్రియ స్తోత్రం సుధి స్తోధరణ ప్రియగా పూర్ణ పూరేద పుణ్య పుణ్య కీర్తింద్రామయగా మనోజవస్తీర్థగరో వసురిదా వసుప్రదగా వసుప్రదో వాసుదేవో వసు వసునాహవి సద్గది సకృతి సదా సద్బుద్ధి సత్పరాయణగా శూరసేనో యదుశ్రేష్ట సన్నివాస స్వామునగా భూదావాసో వాసుదేవ सर्वासुनिलयोनलगा दर्पगा दर्पदौ धृतौ दुर्धरौ दपराजितगा विश्वमूर्तिर् महामूर्तिर् दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननगा एगो नेग सभा किं यत्तत् पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलगा सुवर्णवर्णो हेमाङ्गो वराङ्गचङ्गदाङ्गदीं वीरकापिशमशून्यो कृदाचीलचञ्चलगा अमान्यमानदो मान्यो लोकस्वामित्रोगधृत् सुमेधामेधजोधन्यः सत्यमेधाधराधरगा तेजो वृषो दुदिधरा सर्वशक्तं प्रदाम्बरगा प्रग्रहो निग्रहो व्यङ्गो नैग शृङ्गो गदाग्रजगा चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भाव चतुर्भेद विधेयपात् समावर्तो निवृतात्मा दुर्जयो दुर्दिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावसो दुरारिः शुभाङ्गो लोकसारङ्ग सुदन्तु सन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दर रत्ननाभसुलोचनः अर्को वाच सनशृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाकृतो महाकृतो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनोन्दनः अमृतशुमृतो सर्वज्ञ सर्वतोमुखः सुलभ सुप्रदर्शित शत्रुजित् चतुर्तापनः नगरो तुम्बरश्वत्त चानो नदनशूदनः सहसाक्षि सप्तजिह्वा सप्तयुत सप्तवाहनः अमूर्तिरन् गोचिन्त्य भयकृद्भयनाशनः अनुर्भृगकृशस्तूलो गुणविज्ञर्गुणो महान् अधृतसुधृतस्वास्य प्राग्वं शोभंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकापदः आश्रमक्षमणक्षामसुवर्णो वायुवाहनः तनुर्धरो धनुर्वेदो दण्डो दैमिदादमः अपराजित सर्वसखा नियन्ता नियमो यमः सत्त्ववंसातुग सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्वर्ग प्रियकृत्प्रतिवर्धनः विकासर्गदिर्ज्योतिसुरज्योद्विगविग् विभुः रविर्विरोचन सूर्य सविता रविरोचनः आनन्दोकुत बुद्भोक्ता सुगतो नैगजोग्रचः अनिर्भिन्न सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्ति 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 दक्षिणः अरुद्रकुण्डली चक्रे विक्रमोचितशासनः शब्दाधिकः शब्दसखः शिशिरशरवरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमणाम्बरः विद्योत्तम विधभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतः पुण्योदसप्ननाशनः वीरः रक्षण सन्तो जीवन पर्यवस्थितः आनन्दरूपानन्द श्रीजितवन्योर्भयपः चतुरस्रोग विरात्मा विदिशो व्यादिशो दिशगा अनादिर्भुर्भुवो लक्ष्मी सूर्यारुजराङ्गदगा जन्नो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाद पुष्पास प्रजाग्रग ऊर्धग सप्तदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिगः भुर्भुवसु स्तरस्तार सविदा प्रपितामहः यज्ञ परितज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञं प्रत्यज्ञ कृतज्ञ यज्ञभुग् यज्ञसाधनः यज्ञादकृतह्य गुह्य अन्नान्नद एव च आत्मयोनि स्वयं जातो वैकान समगानः देवगीनन्दन सशाशिदीश पावनाशनः शङ्खप्रणन्दगी चक्रे शाङ्गधन्वा गदाधरः रथाङ्गपाणि रक्षोभ्य सर्वप्रकरणायुधः सर्वप्रकरणायुधो नम इति वनमाली गति शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु वनमाली गति शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु वनमाली गति शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायणो विष्णु वासुदेव परीक्षितु वासुदेव परीक्षितो ओं नम इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषनं प्रकीर्तितं य इदं शृणुयानि तमेचापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् समुत्रे खजमानवः वेदान्तको ब्राह्मणः स्वक्षत्रियो विजयी भवेत् वैश्वोदनसमृद्धया साक्षुत्र सुखम् आप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कमी प्रजाति चाप्नुयात् प्रजाः भक्तिमान्य सदोताय शुद्धगतो मानसः सहस्रं वासुदेवस्य नाम्ना मेदत् प्रकीर्तयेत् यश प्राप्नोति विपुलं यादि प्राधान्यमेव च अचलां श्रेय प्राप्नोति नुक्त्यां न भयमखितकोचिदाप्नोति वीरं तेजश्च विन्दति भवद्यरोगो द्विधिवान् बलरूपगुणान्वितः रोगार्थं मुच्यते रोगात् बन्धो मुच्यते बन्धनात् भयन् मुच्यते भीतस्तु मुच्येदावन आवदः दुर्गा नित्यरथशो पुरुषोत्तमं सुवर्णाम सहस्राणि नित्यमुक्तिसमन्वितः वासुदेव श्रीयमर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानां विद्यते क्वचित् जन्म मृत्युञ्जराव्याधि भयं नैव विजायते इमं सममदीयेन श्रद्धा भक्तिसमन्वितः विजयतात्मसकक्षान्ति श्रीधृति स्मृतिकृतिभिः न क्रोधो न च मात्सर्यो न लोभो न शुभामतिः पावनीकृत पुण्यानां भक्तानां पुरुषोत्तमे देवसचन्द्रार्क नक्षत्रकं दिशो दुर्महोत
स्तुतिः वासुदेवस्य वीरेण विदृतानिमात्मनः सहस्रासुर गन्धर्वं साक्षरगराक्षसं जगदुषे वर्धते कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धि सत्तं तेजोबलं धृतिः वासुदेवात्मनः ज्ञानक्षेत्रं क्षेत्रं एव च सर्वागमनमाचारप्रथमं परिकल्पते आचारप्रभो धर्मो धर्मस्य परपुरच्युतः ऋषि अपि द्रौदेवा महाभूतानि धातवः जङ्गमाजङ्गमं चदं जगन्नारायणोद्भवं योगो ज्ञानं तदा सांख्यं विद्याशिल्पति कर्म च वेदशास्त्राणि विज्ञानमेतस्सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथक् भूतानि नेकशः त्रिलोक्यान् व्याप्य भूतात्मा भुक्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्वासेन कीर्तितं फणैते इच्छत्पुरुषश्रेय प्राप्नुं सुखानि च विश्वेश्वरं भजन् देवं जगदप्रभुमव्ययं भजन्ति ये पुष्कराक्ष नदयान्ति पराभवं नदयान्ति पराभवं नम इति श्री अर्जुनोवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानां ऋतानां त्राता भजनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव शोकमेकेन श्लोकेन सुदेवन संशयो नम इति श्रीव्यासोवाच वासनादोस देवस्य वासिदम्भुवनत्रयं सर्वभूतनिवासति वासुदेव नमस्ते श्रीवासुदेव नमस्ते नम इति श्रीपार्वतीवाच केनोपायेन लेखुना विष्णु नामसहस्रकं पठितरि पण्डितर्नित्य सोढुमिच्छाम्यहं प्रभो श्रीईश्वरोवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्य राम नाम वरान्ये श्रीराम नाम वराननो नमेति श्री ब्रह्मोवाच नमस्कन्दाय सहस्रमूर्ते सहस्रपादाय शिरोर्भाग्वे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुधारणे नमः सहस्रकोटियुधारणे नमो नमः इति श्री सञ्जयवाच यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धरः तत्र श्री विजयो बुद्धिर्ध्रुवा निधिर्मधुर् मम श्री भगवानुवाच अनन्या चिन्तयन्तो मां ये जनाः परिभासते तेषां नित्याभियुक्तानां योगक्षेममाम्यं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे अर्थाभिशनाशरातपीता कोरेषु च व्याधिषो वर्तमानाः सत्कृत्य नारायण शब्दमात्रं तदुःखादुकिनो भवन्तु कायेन वाचा मनसेन्द्रियर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्य सकलं परस्मै नारायणेति समर्पयामि ओम नमो भगवते वासुदेवाय थैंक यू।